अथ श्री विष्णुरक्षास्तोत्रम् अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः। आग्नेयामरविन्दाक्षो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः। स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः। मम श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजः कटिं पातु सुधाहरः। उरु पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं। यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्।
एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुण संवादे श्री गरुण कवचम्। अथ श्री विष्णु स्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्ताय दिविजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने सच्चिद्रूपाय सौम्याय नमः। सर्वार्घनाशिने नमः। कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानिकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्ताय मृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः। सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्दोमृतात्मा वरदः सशाकः श्रेयांसे महं प्रददातु देवः। दधीशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः पोषयन्त्रोषधीवनं सर्वानरसहेतुतं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु
गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरम् प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः अथ श्री गरुणकवचम् श्रीगणेशाय नमः। अस्य श्री गरुणकवचस्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप्छन्दः मम श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। शिरो मे गरुणः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुधाहरः उरु पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुण संवादे श्री गरुण कवचम्।
अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश, नमस्ते भक्तवत्सल, नमस्ते करुणाराशे, नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय, अच्युताय व्ययाय च, कृष्णाय वासुदेवाय, सर्वाध्यक्षाय साक्षिणे, लोकस्थाय हृदिस्थाय, अक्षरायात्मने नमः। अनन्ताय दिविजाय, आद्यायाखिलरूपिणे, यज्ञाय यज्ञपतये, माधवाय मुरारये, जलस्थाय स्थलस्थाय, सर्वगाय मलात्मने, सच्चिद्रूपाय सौम्याय, नमः सर्वार्घनाशिने, नमः कालाय कलये, कामितार्थप्रदाय च, नमो दान्ताय शान्ताय, विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय, वेधसे विश्ववासिने, सुराध्यक्षाय सिद्धाय, श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय, नमस्ते मोक्षदायिने, पुरुषोत्तमाय पुण्याय, पद्मनाभाय भास्वते, आग्रेसराय तुलाय, आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय, जितामित्राय जीविने, वेदवेद्याय विश्वाय, नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय, ज्ञानदायाखिलात्मने, धुरन्धराय धुर्याय, धराधाराय ते नमः। नारायणाय सर्वाय, राक्षसानिकवैरिणे, गुह्याय गुह्यपतये, गुरवे गुणधारिणे, कारुण्याय शरण्याय, कान्तायामृतमूर्तये, केशवाय नमस्तेस्तु, नमो दामोदराय च, संकर्षणाय सर्वाय, नमस्त्रैलोक्यपालिने, भक्तप्रियाय हर्ये, नमः सर्वार्तिनाशिने, नानाभेदविभेदाय, नानारूपधराय च, नमस्ते भगवान् विष्णु, पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी, श्वेतधुतिर्दण्डधरो द्विबाहुः, छन्दोमृतात्मा वरदः शशाकः, श्रेयांसे महं प्रददातु देवः। दधीशकतुषाराभं, क्षीरोदार्णवसम्भवं, नमामि शशिनं सोमं, शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो, रोहिणीसहितः प्रभुः, हरस्य मुकुटावास, बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः, पोषयन्त्योषधीवनं, सर्वानरसहेतुतं, नमामि सिन्धुनन्दनं। राकेशं तारकेशं च, रोहिणीप्रियसुन्दरं, ध्यायता सर्वदोषघ्नं, नमामिन्दुं मुहुर्मुहुः। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः, केशवः पातु पादौ मे, जङ्घे नारायणोऽवतु, माधवो मे कटिं पातु, गोविन्दो गुह्यमेव च, नाभिं विष्णुश्च मे पातु, जठरं मधुसूदनः, उरु त्रिविक्रमः पातु, हृदयं पातु मे नरः, श्रीधरः पातु कण्ठं च,
ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप् मम श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। शिरो मे गरुणः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुधाहरः उरु पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुड़ संवादे श्री गरुड़कवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे
नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः अनन्ताय दिविजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः ऋषिकेशाय धर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायणाय सर्वाय राक्षसानिकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्दोमृतात्मा वरदः सशाकः श्रेयांसे महं प्रददातु देवः दधीशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणः पोषयन्त्योषधीवनं सर्वानरसहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत
वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरम् प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप् मम श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुधाहरः उरु पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुड संवादे श्री गरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे
लोकस्थाय हृदि स्थाय अक्षरायात्मने नमः अनन्ताय दिविजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः ऋषिकेशाय धर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते अग्रेसराय तुलाय अग्रेसरायात्मने नमः जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायणाय सर्वाय राक्षसानिकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्दोमृतात्मा वरदः सशाकः श्रेयांसे महं प्रददातु देवः दधीशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणः पोषयन्त्योषधीवनं सर्वानरसहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः
पश्चान्नारायणः शङ्के नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरम् प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुणकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुणकवचस्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप्छन्दः मम श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। शिरो मे गरुणः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुधाहरः उरु पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुण संवादे श्री गरुणकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः अनन्ताय दिविजाय आद्यायाखिलरूपिणे
यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः ऋषिकेशाय धर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायणाय सर्वाय राक्षसानिकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्दोमृतात्मा वरदः सशाकः श्रेयांसे महं प्रददातु देवः दधीशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणः पोषयन्त्योषधीवनं सर्वानरसहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्
उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः। मम श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुधाहरः उरु पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा सुपर्णः पातु मे पादौ तार्क्षपादाङ्गुली तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुड संवादे श्री गरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः अनन्ताय दिविजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने सच्चिद्रूपाय सौम्याय
नमः सर्वार्घनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायणाय सर्वाय राक्षसानिकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्दोमृतात्मा वरदः सशाकः श्रेयांसे महं प्रददातु देवः दधीशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणः पोषयन्त्रोषधीवनं सर्वानरसहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः।